शुक्लाम्बरधरम् विष्णुम् शशिवर्णम् चतुर्भुजम् प्रसन्नवदनम् ध्यायेत् सर्वविघ्नोपशान्तये। यस्य द्विरदवक्त्राद्याः पारिषद्याः परशतम् विघ्नम् निघ्नन्ति सततम् विश्वक्सेनम् तमाश्रये। व्यासम् वसिष्ठनप्तारम् शक्तेः पौत्रमकल्मषम् पराशरात्मजम् वन्दे सुखतातम् तपोनिधिम्। व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे नमो वै ब्रह्मनिधये वासिष्ठाय नमो नमः। प्रणो देवी सरस्वती वाजेभिर्वाजिनीवती धीनामविद्यवतु। तैत्तरीय संहितान्तर्गत कृष्णयजुर्वेद संहिता प्रथमकाण्डप्रारम्भः। ॐ श्रीगुरुभ्यो नमः। हरिः ॐ। गणानां त्वा गणपतिं हवामहे कविं कवीनामुपमश्रवस्तमम्। ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पदानः शृण्वन्नोतिभिः क्षीरसादनम्। ॐ महागणपतये नमः। इषेत्वायवस्थोपायवस्थदेवो वः सविता प्रार्पयतु श्रेष्ठतमाय कर्मण आप्यायध्वमग्नियादेव भागमूर्जस्वते पयस्वते प्रजापतिरणमेवा अयक्ष्मामावस्थेन नीशतमाघशगुंसो रुद्रस्य हेतिः परिवावृणक्तु ध्रुवा अस्मिन् गोपतौ स्यादबह्वीर्यजमानस्य पशून् पाहि। यज्ञस्य घोषदसि प्रत्युष्टकम् रक्ष प्रत्युष्टा आराधयः प्रेयमगाधिषणा बर्हिरच्छ मनुना कृता स्वधया विदष्टा तावहन्ति कवयः पुरस्तात् देवेभ्यो जुष्टमिह बर्हिरासदे देवानां वरिषूतमसि वर्षवर्धमसि देव बर्हिर्मा त्वान्वङ्मातिर्यक्पर्वतेनाध्यासमा क्षेत्रादेमारिषम् देव बर्हिः शतवर्षम् विरोह सहस्रवर्षाभिवयगम् मृगेम पृथिव्याः संवृजः पादिषु सम्भृता त्वा शम्भराम् यदित्यैरास्नाधीन्द्राण्ये सन्नहनम् पूषा ते ग्रन्थिम् ग्रथ्नावसदेमास्थादिन्द्रस्य त्वा बाहुभ्यामुद्यक्षे बृहस्पतेर्मूर्धाहरा र्वन्दरेक्षमन्विहि गममसि शुन्धब्दम् देव्याय कर्मणे देवयज्ञायै मातरिष्वनो घर्मो सिद्ध्यौरसि पृथिव्यसि विश्वधायासि परमेण धाम्नाद्रिगुंहस्तमाह्वार्वसूनाम् पवित्रमसि शतधारम् वसूनाम् पवित्रमसि सहस्रधारगम् हुतस्तोको हुतो द्रप्सोऽग्नये बृहते नाकाय स्वाहा द्या वा पृथिवीभ्यागुंसा विश्वायुः सा विश्वव्यता सा विश्वकर्मा सम्पृच्छध्वमृतावरेरोर्मिणेर्मधुमत्तमा मन्त्राधनस्य सातये सोमेन त्वातनश्मीन्द्राय दधि विष्णो हव्यगं रक्षस्व। कर्मणेवाम् देवेभ्यः शकेयम् वेदायत्वा प्रत्युष्टकम् रक्ष प्रत्युष्टा अरातयो धूरसिधोर्वधोर्वन्तम् धोर्वदयोऽस्मान् धोर्वदितम् धोर्वयम् वयम् धोर्वामस्त्वम् देवानामसि तस्मितमम् पप्रितमम् जुष्टतमम् वह्नितमम् देवहूतममः कृतमसि हविर्धानन्द्रिगंहस्वमाह्वा मित्रस्य त्वा चक्षुषा प्रेक्षेमाभेर्मासंवित्थामा त्वा हिगुंसिषमुरुवाताय देवस्य त्वा सवितुः प्रसवेऽश्विनार्बाहुभ्याम् ओष्णो हस्ताभ्यामग्रये जुष्टम् निर्वपाम्यग्नेशोमाभ्यामिदम् देवानामिदमुनः सहस्फात्यै त्वा नारात्यै सुपरभिविक्षेषम् वैश्वानरम् ज्योतिर्दृगुंहन्ताम् दुर्व्याद्या वा पृथिव्योरुर्वन्तरिक्षमन्भिह्यदित्यास्वोपस्थे साधयाम्यग्ने हव्यगुं रक्षस्व। देवो वः सवितोत्पुनात्वच्छिद्रेण पवित्रेण वसोः सूर्यस्य रश्मिभिरापो देवीरग्रे भुवोऽग्रे भुवोऽग्र इमं यज्ञं नयताग्रे यज्ञपतिं धत्तयुष्मानिन्द्रो वृणीत वृत्रतोर्ये यूयमिन्द्रमवृणीध्वं वृत्रतोर्ये प्रोक्षितास्थाग्नये भोजुष्टं प्रोक्षाम्यग्ने सोमा सुन्धर्धम् देव्याय कर्मणे देवयज्ञाय अवधूतकुं रक्षोऽवधूता अरातयोदित्यास्त्वगसि प्रतित्वा पृथिवीवे त्वधिषवणमधिवानस्पत्यम् प्रतित्वादित्यास्त्वग्वे त्वग्नेस्तनोरधिवाचो विसर्जनम् देववीतये त्वा गृह्णाम्यद्रिरधिवानस्पत्यः सहितम् देवेभ्यो हव्यकम् सुशमिष विश्वेशमावदोर्जमावदद्युमद्वरदभयगुम् सङ्घातम् ज्येष्मवर्षवृद्धमधिप्रतित्वा वर्षवृद्धम् वेत्तु पराभूतकुम् रक्षः पराभूता अरातयो रक्षताम् भागोऽधिवायुर्भो विविनक्तु देवो वः सविता हिरण्यपाणिः प्रतिगृह्णातु। अवधूतकम् रक्षोऽवधूता अरातयोदित्यास्त्वगति प्रतित्वा पृथिवीवे त्वधिवष्टम्भनिरधि प्रतित्वादित्यास्त्वग्वे त्वधिषणाधिपर्वत्या प्रतित्वा दिवस्कम्भनिर्वे त्वधिषणाधिपार्वतेयी प्रतित्वा पर्वतिर्वे त्वदेवस्य त्वादवितप्रसवेऽश्विनार्बाहुभ्याम् पूष्णा हस्ताभ्यामधिवपामि धान्यमतिथिमिहि देवान् प्राणायत्वा पानायत्वा व्यानायत्वा दीर्घामनुप्रसिद्धिमायुषेधाम् देवो वः सविता हिरण्यपाणिः प्रतिगृह्णातु। धिष्ठिरधिब्रह्म यच्छापाग्नेऽग्निमामातम् च हिनिष्कव्यादगुम् सेधा देवयजम् वह निर्दग्धगुम् रक्षो निर्दग्धारातयो ध्रुवमधिपृथिवीम् दृगुंहायदृगुंह प्रजाम् दृगुंहस जातानस्मै यजमानाय पर्यूह धर्णमस्यन्तरिक्षम् दृगुंह प्राणम् दृगुंहापानम् दृगुंहस जातानस्मै यजमानाय पर्यूह धरुणमधि दिवम् दृगुंह चक्षुर्दृगुंह श्रोत्रम् दृगुंह जातानस्मै यजमानाय पर्योह धर्मासि दिशो दृगुंह योनिम् दृगुंह प्रजाम् दृगुंह जातानस्मै यजमानाय पर्योह गृहस्थ प्रजामस्मै रयिमस्मै जातानस्मै यजमानाय पर्योह भृगूणामङ्गिरसाम् तपसादप्यध्वञ्यानि घर्मे कपालान्निव वेधसः। ओष्णस्तान्यव्रत इन्द्रवायू विमुञ्चताम् संवपामि समापो अद्भिरग्मत समोषधयोरसेन सगुम् रेवतेर्जगतेभिर्मधुमतेर्मधुमतेभिः सृज्यध्वमद्भ्यः परिप्रजातास्तमद्भिः पृच्छध्वम् जनयत्यै त्वा संयोम्यग्नये त्वाग्ने सोमाभ्याम् मखस्य शिरोति घर्मोऽधि विश्वायुरुप्रथस्वरुते यज्ञपतिः प्रथताम् त्वचम् गृह्णे स्वान्तरितकम् रक्षोऽन्तरिता अरातयो देवस्त्वादविराश्रवयतु परिशिष्टे अधिनाकेऽग्निष्टे तनुवम् मातिधागग्ने हव्यगुम् रक्षस्व सम्ब्रह्मणा वृक्षस्वैकताय स्वाहा द्विताय स्वाहा त्रिताय स्वाहा। आदद इन्द्रस्य बाहुरसि दक्षिणः सहस्रभृष्टिः शततेजा वायुरसि सिग्मतेजा पृथिविदेवयजन्योषध्यास्ते मूलम् माहिगुंसि शमपहतोरनुः पृथिव्यै व्रजम् गच्छ गोस्थानम् वर्षतु ते द्यौर्वधानदेवसवितः परमस्याम् परामतिशतेन पाशैर्योऽस्मान् द्वेष्यम् च वयम् दुष्मस्तमतो मामौघपहतो पृथिव्यै देवयजन्ये व्रजम् गच्छ गोस्थानम् वर्षतु ते द्यौर्वधानदेव सवितः परमस्याम् परावति। शतेन पाशैर्योऽस्मान् द्वेष्ट्रियम् च वयम् विष्मस्तमतो मामौगपहतो पृथिव्या अदेव यजना व्रजम् गच्छ गोस्थानम् वर्षतु ते द्यौर्वधानदेव सविदः परमस्याम् परावति शतेन पाशैर्योऽस्मान् द्वेष्ट्रियम् च वयम् विष्मस्तमतो मामौगररुस्ते दिवम् मास्कान् परिगृह्णन्तु गायत्रेण छन्दसा रुद्रास्त्वा परिगृह्णन्तु त्रैष्टुभेन छन्दसादित्यास्त्वा परिगृह्णन्तु जागतेन छन्दसा देवस्य सवितुः सवे कर्म कृण्वन्ति वेदसरितमश्रुतसदनमश्रुतश्रीरतिधा अधिस्वधा अस्युर्वीचाधिवस्वीचाधिपुरा क्रूरस्य विसृपो विरप्सिन्नुदादाय पृथिवीम् जीरदानुर्यामैरयम् चन्द्रमधिस्वधाभिस्ताम् धीरासो अनुदृश्य यजन्ते। प्रत्युष्टकम् रक्ष प्रत्युष्टा अरातयोऽग्नेर्वस्ते तिष्ठेन तेजसा निष्ठपामि गोष्ठम् मा निर्वृक्षम् वाजिनम् त्वा पत्मसाहगुम् सम्माद्विवाचम् प्राणम् चक्षुश्रोत्रम् प्रजायोनिम् मा निर्वृक्षम् वाजिनीम् त्वा सपत्नसाहीगुम् सम्माज्ञासानासौ मनसम् प्रजागुम् सौभाग्यम् तनो अग्नेरणव्रता भूत्वा सन्नः केषु कृतायकम् सुप्रजसस्त्वा वयगुम् सुपत्नीरुपसेदिम अग्ने सपत्रदम्भनवलब्धासो अदाभ्यम् इमम् विश्याभिवरुणस्य पाशंयमबध्रीत सविता सुकेतः धातुश्च योनौ सुकृतस्य लोके स्योनम् मे सह पत्या करोमि समायुषासम् प्रजया समग्ने वर्चसा पुनः सम्पत्नीपत्याहम् गच्छे समात्मा तनुवा मम महीनाम् पयोऽस्योषधीनागुम् रसस्तस्य ते क्षीयमाणस्य निर्वपामि महीनाम् पयोऽस्योषधीनागुम् रसोदब्धेन त्वा चक्षुषा वेक्षे सुप्रजास्त्वा तेजोऽधितेजो नुप्रेक्ष्यग्निस्ते तेजो मा विनैरग्नेर्जिह्वासि सुभोर्देवानाम् धाम्ने धाम्ने देवेभ्यो यजुषे यजुषे भव शुक्रमधिज्यो ज्योतिरभितेजोऽसि देवो वः सवितोत्पुनात्वच्छिद्रेण पवित्रेण वसो सूर्यस्य रश्मिभिः शुक्रम् त्वा शुक्रायाम् धाम्ने धाम्ने देवेभ्यो यजुषे यजुषे गृह्णामि ज्योतिस्त्वा ज्योतिष्यर्तिस्त्वार्चिषि धाम्ने धाम्ने देवेभ्यो यजुषे यजुषे गृह्णामि। कृष्णास्याकरेष्टोऽग्नये त्वा स्वाहा वेदिरसि बर्हिते त्वा स्वाहा बर्हिरसि सुभ्यः त्वा स्वाहा दिवे त्वान्तरिक्षाय त्वा पृथिव्यै त्वा स्वधा पितृभ्योर्भवबर्हिषद्भ्य ऊर्जा पृथिवीम् गच्छत विष्णोस्तोपोऽस्योर्णामृतम् त्वा स्पृणामि स्वासस्थम् देवेभ्यो गन्धर्वोऽसि विश्वावसुर्विश्वस्मादीशतो यजमानस्य परिधिरिडगीडित इन्द्रस्य बाहुरसि दक्षिणो यजमानस्य परिधिरिडगीडितो मित्रावरुणौ त्वोत्तरतः परिधत्ताम् ध्रुवेण धर्मणा यजमानस्य परिधिरिडगीडितः सूर्यस्त्वा पुरस्तात् पादुकस्याश्रितविशस्या वीतिहोत्रम् त्वा कवेद्युमन्तकम् समिधीमह्यग्ने बृहन्तमध्वरे विशो यन्त्रस्थो वसूनागम् रुद्राणामादित्यानागम् सरसि घृता नाम्ना प्रियेण नाम्ना प्रिये सदसि दैता असदन् सुकृतस्य लोके विष्णो पाहि पाहि यज्ञम् पाहि यज्ञपतिम् पाहि मा यज्ञनियम्। भुवनमसि विप्रथस्वाग्नेयष्टरिदम् नमः। जुह्वेऽग्निस्माह्वयति देवयज्ञाया उपभृतेहि देवस्माद्विदाह्वयति देवयज्ञाया अग्ना विष्णो मा वामवक्रमिषम् विजिहाथाम् मा सन्ताप्तम् लोकम् मे लोककृतो कृणुतम् विष्णोस्थानमधीत इन्द्रो अकृणोद्वीर्याणि समारभ्योऽर्धो अध्वरोति विश्वशमः कृतो यज्ञो यज्ञपतेरिन्द्रावान् स्वाहा बृहद्भाः पाहिमाग्ने दुश्चरितादा मा सुचरिते भज मखस्य शिरोधिसञ्ज्योतिषा ज्योतिरङ्क्ताम् वाजस्य मा प्रसवेनो ग्राभेणोदग्रभीत् अथा सपत्नागुम् इन्द्रो मे निग्राभेणाधरागुम् अकः उद्ग्राभम् च निग्राभम् च ब्रह्मदेवा अविवृधन् अथा सपत्ना इन्द्राग्नि मे विशोचीनान्यस्यताम् वसुभ्यस्त्वा रुद्रेभ्यस्त्वादित्येभ्यस्त्वात्तगुम् रिहाणाभियन्तु वयः प्रजायोनिम् निर्मृक्षमाप्यायन्तामावोषधयो मरुताम् पृषदयस्थदिवम् गच्छ ततो नो वृष्टिमेरय आयुष्पाग्ने स्यायुम् मे पाहि चक्षुष्पाग्ने चक्षुर्मे पाहि ध्रुवाधिजम् परिधिम् पर्यधत्था अग्ने देवमणिभिर्वीयमानः अन्तकेतमनुजोषम् भरामिने देशत्वदपचेतया तै यज्ञस्य पाथ उपसमितगुम् सर्गश्रावभागाश्चेषा बृहन्तः प्रस्थयेष्ठापर्गिरदश्च देवा इमाम् वाचमुविश्वे गृणन्त आसद्यास्मिन् परिषिमादयध्वमग्नेर्वामपन्नगृहस्य सदसि सादयामि सुम्नाय सुम्निनी सुम्ने माधत्तम् धुरिधुर्यौ पादमग्ने दग्धायोषीततन पाहि माद्यदिवः पाहि प्रसिद्ध्यै पाहि दुरिष्ट्यै पाहि दुरध्मन्यै पाहि दुष्करितादविषन्नः पितुम् कृणुदुरदायो निज्ञस्वाहा देवागादिविदो गातुम् विद्वा गातुविदमनसस्पद इमन्नो देवदेवेषु यज्ञज्ञ स्वाहा वाचि स्वाहा वादेधाः उभावामिन्द्राग्नी आहुवध्या उभारासदः सहमादयध्यै उभादातारा विषागुम् रयेणामुभावाजस्य सादये हुवेवाम् अश्रभगुम् विभूरितावत्तरा वाम् विजामातुरुतवाघास्यालात् अथा सोमस्य प्रयति युवभ्यामिन्द्राग्ने स्तोमम् जनया विनव्यम् इन्द्राग्नेन पतिम् पुरोधासपत्नीरधोनुतम् साकमेकेन कर्मणा शुचिन्मस्तोमन्नवजातमद्येन्द्राग्नेरवृत्रहणा जुषेथा उभाहिवागुम् सुभवाजो भवेमिता वाजगुम् सद्य उशते धेष्ठा वयमुत्वापशस्पथे रथम् न वाजसादये धिये पोषन्न युज्महि पथस्पथः परिपतिम् वचस्या कामेन कृतो अभ्याननर्कम् स नो राधश्चुरुधश्चन्द्राग्राभियम् धियगुम् सीषधाभिप्रपूषा क्षेत्रस्य पतिना वयगुम् हितेन वजयामसि गामश्वम् पोषयित्वा स नो मृडातीदृशे क्षेत्रस्य पते मधुमन्तमोर्मिन्धेनुरिभवयो अस्मासु सूक्ष्मा मधुश्च्युतम् घृतमिव सुपोतमृतस्य नः पदयो मृडयन्तु अग्नेन सुपथा राजे अस्मान् विश्वानि देव वयुनानि विद्वान् योऽध्यस्मज्जुहुराणवेनो भूयिष्ठान् ते नवभुक्तिम् विधेम आदेवानामपि पन्थामजन्मयच्छक्नवामतदनुप्रवोढुम् अग्निर्विद्वान् स यजास्य दुहो दासो अध्वरान् स ऋतून् कल्पयाति यद्वाहिष्ठम् तदग्नये बृहदर्च विभावसो महिषीवत्त्वद्रयस्त्वद्वाजामुदीरते अग्ने त्वम् पारयानव्यो अस्मान् स्वस्तिभिरति दुर्गाणि विश्वा पूश्च वृक्षे बहुलानमुर्वी भवातो गायतनयाय संयोः। त्वमग्ने व्रतपासि देव आमर्त्येष्वा तय्यज्ञेष्वेद्यः यद्वो वयम् प्रविनाम व्रतानि विदुषाम् देवा अभिदुष्टरासः अग्निष्टद्विश्वमापृणादि विद्वानेभिर्देवागम् ऋतुभिः कल्पयाति। ॐ आपवन्दन्तु जीवसे दीर्घायुत्वाय वर्चसवोषधेत्रायस्वैनग्स्वधिते मैनगंहिगंसेर्देवश्रूरेतानि प्रवपे स्वस्त्युत्तराण्यशीयापो अस्मान् मातरः शुन्धन्तु घृतेन नो घृतपवः पुनन्तु विश्वमस्मत्प्रवहन्तु विप्रमुदाभ्यः शुचिरा भूतये विसोमस्य तनोरसि तनुवम् मे पाहि महीनाम् पयोधिवर्चोधा अधिवर्चो मयि धेहि वृत्रस्य गणेनिकासि चक्षुष्वाहसि चक्षुर्मे पाहि यत्पदिस्त्वा पुनातु वाक्पदिस्त्वा पुनातु देवस्त्वा सविता पुनात्वच्छिद्रेण पवित्रेण वसो सूर्यस्य रश्मिभिस्तस्य ते पवित्रपदे पवित्रेण यस्मैकम् पुनेच्छकेयमावो देवासरीमहे सत्यधर्माणो अध्वरे यद्वो देवास आगुरे यज्ञियासो हवामह इन्द्राग्नि द्यावा पृथिवी आपवोषधीस्तम् दीक्षाणामधिपतिरसीहमासन्तम् पाहि आगोत्यै प्रियजेऽग्नये स्वाहा मेधायै मनसेऽग्नये स्वाहा दीक्षायै तपसेऽग्नये स्वाहा सरस्वत्यै भूष्णेऽग्नये स्वाहापो देवीर्बृहतीर्विश्वशम्भुवो द्यावा पृथिवी उर्वन्तरिक्षम् बृहस्पतिर्नो हविषा वृधातु स्वाहा विश्वे देवस्य नेतुर्मत्तो वृणीत सख्यम् विश्वे राय शुद्ध्यम् वृणीत पुष्यते स्वाहा सावयोः शिल्पे हस्ते वामारभेदे वा पादमास्य यज्ञस्योदृच इमान्धिरगुं शिक्षमाणस्य देवक्रतुम् दक्षम् वरुणशगुं शिशाधिजयादि विश्वादुरितातरेम सुकर्माणवधिनावगुं रुहेम ऊर्जस्याङ्गिरस्योर्णम् व्रतावोर्जम् मे यच्छ पाहि मामाहिगुं सेर्विष्णोः शर्मासि शर्म यजमानस्य शर्म मे यच्छ नक्षत्राणाम् मातीकाशात् पाहीन्द्रस्य योनिरसि मामाहिगुंसे कृष्यै त्वा तु सस्यादेतु विप्पलाभ्यस्तौषधेभ्यः सोपस्था देवो वनस्पतिरोर्ध्वो मा बाह्योदृज स्वाहा यज्ञम् मनसा स्वाहा द्यावा पृथिवीभ्याः स्वाहोरोरन्तरिक्षात् स्वाहा यज्ञम् वातादारभे दैवेन्द्रियम् मनामहे सुमृडीकामभिष्टये वर्चोधाम् यज्ञवाहसगुम् सुपादानो असद्वशे ये देवा मनो जाता मनो युजः सुदक्षा दक्षपितारस्तेन पान्तु तेनो वन्तु तेभ्यो नमस्तेभ्यः स्वाहाग्ने त्वगुम् सुजागृहि भयगुम् सुमन्दिरीमहि गोपायनस्वस्तये प्रबुधेनः पुनर्ददः त्वमग्ने प्रथमासि देव आमर्त्येष्वा तय्यज्ञेष्वेद्यः विश्वे देवा अभिमामावृत्रम् पोषा सन्न्यासो मोराधसा देवः सविता वसोर्वसुधा पारा स्वे यत्सोमा भूयो भरवा पुनन् पूर्त्या विराधिमाहमायुषा चन्द्रमसि मम भोगाय भव वस्त्रमसि मम भोगाय भवोस्रासि मम भोगाय भव हयोऽसि मम भोगाय भव शागोऽसि मम भोगाय भव मेषोऽसि मम भोगाय भव वायवे त्वा वरुणाय त्वा नैऋत्यै त्वा रुद्राय त्वा देवीरापो अपान्नपाद्यभोर्मेहविष्यन्द्रियावान्मजिन्तमस्तम् भोमावक्रमिषमच्छिन्नन्तम् त्वम् पृथिव्या अनुगेशम् भद्रादभिश्रेयः प्रेहि बृहस्पतिः पुरएता ते अस्मक्षेमवस्य वरा पृथिव्या आरे शत्रून् कृणिहि सर्ववीर। इदमगन्मदेव यजनम् पृथिव्या विश्वे देवाय यजुषन्त पूर्वऋक्सामाभ्याम् यजुषा सन्तरन्तो रायस्पोषेण समिषामदेम। इयन्ते शुक्रतनोरिदम् वर्चस्तया सम्भवभ्राजम् गच्छ दूरसि धृता मनसा जुष्टा विष्णवे तस्यास्ते सत्यसवदः प्रसवे वाचो यन्त्रमसीय स्वाहा शुक्रमस्य मृतमसि वैश्वदेवगम् हविः सूर्यस्य चक्षुरारुहमग्ने रक्ष्णः कनीनिकाञ्जजेतसेभिरीयसे भ्राजमानो विपश्चिताचिदसि मनासि धीरसि दक्षिणासि यज्ञया क्षत्रियास्य भगतश्रेष्णीतानः सुप्राची सुप्रतीची सम्भवमित्रस्त्वा प्रतिबध्नातु पूषाध्वनः पात्विन्द्रायाध्यक्षायानुत्वा माता अन्यतामनुपितानुभ्राता सखभ्यो न सखासयो सा देवि देवमच्छेन्द्राय सोमकम् रुद्रस्त्वा वर्तयतु मित्रस्य पथा स्वस्ति सोमसखा पुनरेहि सह रय्या। पश्यसि रुद्रास्य दिरस्यादित्यासि शुक्रासि चन्द्रासि बृहस्पतिस्त्वा सुम्नेरन्वतु रुद्रो वसुभिराजिकेतु पृथिव्या स्वामूर्धन्नाजिघर्मि देवयजनगिरायाः पदे यसपति स्वाहा परिलिखितकुम् रक्षः परिलिखिता अरातय इदमहकुम् रक्षसो देवा अभिकृन्ता विजोऽस्मान् वेष्टियम् च वयम् विष्म इदमस्य ग्रीवा अभिकृन्ताम्यस्मे रायस्त्वे रायस्त्वोते रायः सन्देवि देव्योर्वश्या पश्यस्वत्पुष्टिमती ते तपेय सुरे तारे तो दधाना वीरम् विजय तव सन्दृशिमाहगुम् रायस्पोषेण वियोषम्। अगुंशुनाते अगुंशुपृच्छताम् परुषा परुर्गन्धस्ते काममवतु मदाजलसो अच्युतो मात्योऽसि शुक्रस्ते ग्रहोभिद्यम् देवगुं सवितारमोऽन्यो कविक्रतुमर्चामि सत्यसवदगुं रत्नसामहिप्रियम् मतिमूर्ध्वायस्यापतिर्भा अधिद्युतत्सवीमनि हिरण्यपानिरविमीत शुक्रतः प्रजाभ्यस्त्वा प्राणायत्वा व्यानायत्वा प्रजास्तमनुप्राणिः प्रजास्त्वामनुप्राणन्तो सोमन्ते क्रीणाम्योर्जस्पन्दम् वयस्पन्दम् वीर्यावन्तमभिमादिशाहगम् शुक्रन्ते शुक्रेण क्रीणामि चन्द्रम् चन्द्रेणामृतमृतेन संयत्ते गोरस्मे चन्द्राणि तपसस्तनोरसि प्रजापतेर्वर्णस्तस्यास्ते सहस्रपोषम् पुष्यन्त्याश्चरमेण पशुना क्रीणाम्यस्मे ते बन्धुर्मयि ते राजश्रयन्तामस्मे ज्योतिः सोमविक्रयितमो मित्रो नगेहि सुमित्रधा इन्द्रस्योरुमाविश दक्षिणमुशन्नुशन्तज्ञस्योनस्योनग्स्वानभ्राजाङ्घारे बम्भारे हस्तसुहस्तकृशानवेदेव सोमक्रयणास्तान् रक्षध्वम् मावोदभन्। उदायुषा स्वायुषो दोषधीनागुम् रथेन पर्जन्यस्य शुष्मेणोदस्थामृतागुम् मनो कुर्वन्तरिक्षमन्वृह्यदित्याः सदोऽस्यदित्याः सदासीदास्तभ्नाद्यावृषभो अन्तरिक्षमुमीतपरिमाणम् पृथिव्या आसीदद्विश्वा भुवनानि सम्राट् विश्वेत्तानि वरुणस्य व्रतानि वनेषु व्यन्तरिक्षम् तथा नवाजवर्वत्सुपयो अग्नियासु हृत्सु वरुणो विक्ष्वग्निन्दिविसूर्यमदधात् स्वममद्रावुदुत्यम् जातवेदसम् देवम् वहन्ति केतवः दृशे विश्वाय सूर्यम् उस्रावेतम् धूर्षाः वनश्रू अवीरहणौ ब्रह्मचोदनौ वरुणस्य स्कम्भनमधि वरुणस्य स्कम्भसर्जनमधि प्रत्यस्तो वरुणस्य पाशः प्रत्यवस्त्वभुवस्पते विश्वान्यभिधामानि मात्वा परिपरे विधन्मात्वा परिपन्थिनो विधन्मात्वा वृकाघायवो मा गन्धर्वो विश्वावसुराधगच्छेनो भूत्वा परापद यजमानस्य नो गृहे देवैः सर्गस्कृतम् यजमानस्य स्वस्त्ययन्यस्य विपन्थामगस्महि स्वस्ति गामनेह संयेन विश्वावैर्वृषो वृणक्ति विन्ददेव सुलमो। सोमो मित्रस्य वरुणस्य चक्षसे महो देवाय नृतगुंसपर्यतदूरे दृशे देवजाताय केतवे दिवस्पुत्राय सूर्याय शकुंसदवरुणस्य स्कम्भनमसि वरुणस्य स्कम्भनर्जनमस्युन्मुक्तो वरुणस्य पाशः अग्नेरादित्यमधि विष्णवे त्वा सोमस्यादित्यमधि विष्णवे त्वादिचेरादित्यमधि विष्णवे त्वाग्नये त्वाराय स्फोषतागुण्ये विष्णवे त्वा श्येनाय त्वा सोमभृते विष्णवे त्वाया ते धामानि हविषा यजन्ति ता ते विश्वा परिभोरस्तु यज्ञङ्गयस्फारः प्रतरणः सुवीरो वीरः प्रचरा सोमदुर्यानदि आसीदवरुणोऽसि धृतव्रतो वारुणमसि संयोर्देवानागुं सख्यान्मा देवानामपसच्छि स्मह्यापदये त्वा गृह्णामि परिपदये त्वा गृह्णामि तनूनप्त्रे त्वा गृह्णामि शाक्वराय त्वा गृह्णामि षट्मन्नो ज्येष्ठाय त्वा गृह्णाम्यनाधिष्टमस्य नाधिष्यम् देवानामोजोभिषस्तिपा अनभिषस्तेऽन्यमनु मे दीक्षाम् दीक्षापतिर्मन्यतामनुतपस्तपस्पतिरञ्जसा सत्यमुपगेशगुं सुविते माधाः अगुंशुरगुंशुस्ते देव सोमाप्यायतामिन्द्रायैकधनविधातुभ्यमिन्द्रप्यायतामा त्वमिन्द्राय प्यायस्वाप्याय सखी सन्या मेधया स्वस्ति ते देव सोमसुत्यामशीयेष्टाराय प्रेते भगाय प्रवृतवादिभ्यो नमो दिवे नमः पृथिव्या अग्ने व्रतपते त्वम् व्रतानाम् व्रतपति मम तनोरेषा त्वयि यादव तनोरियगुंसामयि सहनौ व्रतपते व्रतिनार्व्रतानि याते अग्ने रुद्रिया तनोस्तया पाहि तस्यास्ते स्वाहा याते अग्ने याशया रजाशया हराशया तनोर्वरिष्ठा यक्वरेष्ठोऽग्रम् वचो अपावधीन् द्वेषम् वचो अपावधीक स्वाहा वित्ताय नेमेऽसि दिक्ताय नेमेऽस्यवतान्मानाथितमवतान्माव्यथितम् विदेरग्निर्नभो नामाग्नेऽङ्गिरो योऽस्याम् पृथिव्यामस्यायुषाणाम् नेहि यत्तेनाधिष्टम् नाम यज्ञयन्तेन त्वादधेऽग्ने अङ्गिरो यो द्वितीयस्याम् तृतीयस्याम् पृथिव्यामस्यायुषाणाम् नेहि यत्तेनाधिष्टम् नाम यज्ञयन्तेन त्वादधे गम्भीरसि महिषेरस्युरप्रथस्वरुते यज्ञपतिः प्रथताम् ध्रुवासि देवेभ्यः शुम्भस्व देवेभ्यः शुम्भस्वेन्द्रघोषस्त्वा वसुभिः पुरस्तात् पादुमनोजवास्त्वा पितृभिर्दक्षिणतः पादु प्रजेतास्त्वा रुद्रैः पश्चात् पादु विश्वकर्मा त्वादित्यैरुत्तरतः पादु गम्भीरसि तपत्नसाहि स्वाहा जिगुंहेरसि सुप्रजावनि स्वाहा जिगुंहेरसि रागस्फोटवनि स्वाहा जिगुंहेरस्यादित्यवनि स्वाहा जिगुंहेरस्यावह देवान् देवयते यजमानाय स्वाहा भूतेभ्यः स्वा विश्वायुरसि पृथिवीं दृगुंह ध्रुवक्षिरक्षन्तरिक्षं दृगुंहाग्नेर्भस्मास्यग्नेः पुरीषमसि युञ्जते मन उत युञ्जते धियो विप्रा विप्रस्य बृहतो विपश्चितः विहोत्रा दधेव युना विरेकयुन्मही देवस्य दवितः परिष्टुतिः सुवाग्देवदुर्यागम् आवददेव श्रुतौ देवेष्वाघोषेथावानो वीरो जायताम् कर्मण्यो यगुम् सर्वेण जीवामयो बहूनाम सद्वशी इदम् विष्णुर्विचक्रमे त्रेधानि दधे पदम् समूढमस्य वागुम् सुर इरावती धेनुमतीभिभूतगुम् सूयवसिनी मनवेशस्ये यस्कभ्राद्रोदसी विष्णुरेते दाधार पृथिवीमभितो मयूखैः। प्राजे प्रेतमध्वरम् कल्पयन्ति ऊर्ध्वम् यज्ञम् नयतम् माये क्वदापरमेधाम् पष्पम् पृथिव्या दिवो वा विष्णुत वा पृथिव्या महो वा विष्णुतवान्तरिक्षाभ्यस्तौ पुनस्तभवभिर्वसव्यैरा प्रयच्छ दक्षिणादोदसव्यात् विष्णोन्मकम् वीर्याणि प्रवोचम् यः पार्थिवानि विममे रजागुम् धियो अस्कभायदुत्तरगुम् ततस्थम् विचक्रमाणस्त्रेधोरुगायो विष्णोरराटमधि विष्णो पृष्ठमधि विष्णोऽश्नप्रेस्थो विष्णोऽस्योरधि विष्णोर्दुरमधि वैष्णवमधि विष्णवे त्वा प्रतिन्न पृथ्वीम् व्याधिराजेवामभागम् विभेन ऋष्वेव न पृथिविन्द्रो नानोस्ताधिविद्य रक्षतस्तपिष्ठैः तव भ्रमासाशुजापदन्त्यनुस्पृशधिषदाशोषुजानः तमोगष्ट्यग्ने जिह्वापतङ्गानसन्दितो विसृज विश्वगुल्काः प्रतिस्पशो विसृजतोऽन्यतमो भवापायुर्विशो अस्यादब्धः यो नो दूरे अघगुंसो यो अन्त्यग्ने वागिष्टे व्यथिरादधर्षीत् उदग्ने तिष्ठ प्रत्यातनुष्मन्यमित्रागुम् वोषदात्यग्महेते यो नो अराजगुम् समिधानचक्रे नीचागुम् दक्षरसर्णदुष्कम् ऊर्ध्वो भव प्रतिविद्याभ्यस्पदा विष्णुष्पदेव्यान्यग्ने अवस्थिरातनुहि यादुजूनाम् जामिमजामिम् प्रमणेहि शत्रून् तते जानाति सुमदैयविष्ठयैव ते ब्रह्मणे गातुमैरत् विश्वान्यस्मै सुदिनानि राजो द्युम्नान्यर्यो विदुरो अभिद्यौत् हेरग्ने अस्तु सुभगः सुदानव्यस्त्वानित्येन हविषाय मुक्तैः विप्रेषदिस्वायुषितुरोणे विश्वेदस्मै सुदिनासासदृष्टिः अर्चामि ते सुमतिङ्घोष्यर्वाक्सन्ते वावाताजरतामियङ्गीः स्वस्वात्वा सुरथा वर्जये मास्मे क्षत्राणि धारयेरणद्यून् इह त्वा भूर्याचरेतु पद्मम् दोषावस्तर्ते दिवागुम् समनद्यून् क्रीडम् दस्ता सुमनसस्तवे माभिद्युम्नातस्थिवागुम् सोजनानाम् यस्मा श्वश्वस्सु हिरण्यो अग्न उपयाति वसुमतारथेन तस्य त्राता भवति तस्य सखायस्तः आदित्यमारुषद्विजोषते महोरुजामि बन्धुतावजोभिस्तन्मा पितुर्गौतमातन्वियाय त्वम् नो अस्य वचरश्चिगिर्धिहोदरिजविष्ठसुक्रतोदमूलाः अश्वप्रयस्तरणयः सुषेवा अतन्द्रासो वृका अश्रविष्ठाः ते वायवः सद्धियञ्जो विषद्याग्ने तवनः पान्तमूला ये पायवो मामधेयन्ते अग्ने पश्यन्तो अन्धम् दुहितादरक्षन् प्ररक्षताम् सुकृतो विश्ववेदादित्सन्तरिद्रिपवो नाहजेभुः त्वया वयगुम् तधन्यस्तोदास्तव प्रणेत्यस्यामवाजानि उभासगुम् सा सूदय सत्यता तेऽनुष्ठुया कृणह्यः क्रयाण अयाते अग्ने समिधा विधेम प्रतिस्तोमगुम् शस्यमानम् गृभाय दहाशसो रक्षसः पाह्यस्मान् ध्रुवो निजो मित्रमहो अवद्यात् रक्षोहणम् वाजिनमाजिघर्मि मित्रम् प्रतिष्ठमुपयामि शर्म सुशानो अग्निक्रतुभिः समिद्धः स नो दिवासरिणः पादु नक्तम् विज्योतिषा बृहता भात्यग्निराविर्विश्वानि कृणुते महित्वा प्रादेवीर्मायाः सहते दुरेवाशिशीते शृङ्गे रक्षते विनिक्षे उदस्वानासो दिविदन्त्वग्नेस्तिग्मायुधा रक्षते हन्तवावु मदेजितस्य प्ररुजन्ति भामानवरन्ते परिबाधो अदेवीः। देवस्य त्वादविदप्रसवेऽश्विना बाहुभ्याम् ओष्णो हस्ताभ्यामादतेऽभिरधिनारिरसि परिलिखितम् रक्षः परिलिखितारादय इदमहं रक्षसो देवा अभिगन्तामियोऽस्मान् वेष्टयम् च वयम् विष्म इदमस्य देवा अभिगन्तामि दिवे त्वान्तरिक्षाय त्वा पृथिव्यै त्वा शुन्धताम् लोकः पितृषदनो यवोऽसि यवयास्मद्वेषो यवयाराधेः पितृणागुं सदनमस्तिर्विवग्रस्तभानान्तरिक्षम् प्रणपृथिवेन्द्रकम् भद्युदानस्त्वा मारुतो विनोदमित्रावरुणयो ध्रुवेण धर्मणा ब्रह्मवनिम् त्वा क्षत्रवनिगम् सुप्रजावनिगम् रायस्पोषवनिम् पर्योहाभिब्रह्मदृगम् ह क्षत्रन्द्रगम् ह प्रजान्द्रगम् ह रायस्पोषन्द्रगम् हृदेन द्या वा पृथिवी आवृणेथामिन्द्रस्य सदोऽसि विश्वजनस्य छाया परित्वा गिर्वणो गिर इमा भवन्तु विश्वतो वृद्धायुमनवृद्धयाजुष्टा भवन्तु जुष्टय इन्द्रस्य स्योरथेन्द्रस्य ध्रुवमस्यैन्द्रमसीन्द्राय त्वा रक्षोहणो बलगहनो वैष्णवान् खनावेदमहन्तम् बलगमुद्वपामि यन्नः समानो यमसमानो निजखानेदमेन मधरम् करोमि यो नः समानो यो समानो राधीयति गायत्रेण छन्दसा वबाढो मनः किमत्र भद्रम् तन्नौ सह विराडजितपत्रः सम्राडसि भ्रातृव्यः स्वराडस्यभिमादिहा विश्वाराडसि विश्वासान्नाष्ट्राणागम् हन्ता रक्षोहणो बलगहनः प्रोक्षामि वैष्णवान् रक्षोहणो बलगहनो वनयामि वैष्णवान् यवोऽसि यवयास्मद्वेषो यवयारादि रक्षोहणो बलगहनो वस्तृणामि वैष्णवान् रक्षोहणो बलगहनोऽभिजुहामि वैष्णवान् रक्षोहणो बलगहना उपदधामि वैष्णवी रक्षोहणो बलगहनो पर्यूहामि वैष्णवी रक्षोहणो बलगहनो परिस्तृणामि वैष्णवी रक्षोहणो बलगहनो वैष्णवी बृहन्नसि बृहद्रावा बृहतीमिन्द्राय वाचम् वद विभोरसि प्रवाहनो वह्निरसि हव्यवाहनश्वात्रासि प्रचेतास्तुतोऽसि विश्ववेदा भुजिरसि नविरङ्घारिरधिरम्भारिरवस्युरसि जुवस्मान् सिन्धोरसि मार्जालीयः सम्राडसि कृशानः परिषद्यो ध्रुवानः प्रतस्माति नभस्मानसंवृष्टोऽसि हव्यसूदर्तथा मासि तुमज्योतिर्ब्रह्मज्योतिरसि सुवर्धामाजोऽस्येकपादगिरसि बुद्धिजोरौध्रेणानीकेन पाहि माग्नेऽपि माहिगुंसि।